श्री सीतारामचंद्र परब्रह्मणे नमः। अध संक्षेपरामायणं तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कस्य वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। चारित्रेण च को युक्तः सर्वभूतेषु को हितः। विद्वान् कः समर्थश्च कस्यैकप्रियदर्शनः। आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः। कस्य बिभ्यति देवाश्च जातरोषश्च संयुगे। एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे। महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम्। श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकिर्नारदो वचः। श्रूयतामिति चामन्त्र्या प्रहृष्टो वाक्यमब्रवीत्। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः। मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः। नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः। विपुलांशो महाबाहुः कम्बुग्रीवो महाहनुः। महोरस्को महेश्वासो गूढजत्रुररिन्दमः। आजानुबाहुः सुशिराः सुललाटः सुविक्रमः। समस्समविभक्ताङ्गः स्निग्धवर्णप्रतापवान्। पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः। धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः। यशस्वी ज्ञानसम्पन्नः शुचिर्वस्वसमाधिमान्। प्रजापतिसमश्रीमान् धाता रिपुनिषूदनः। रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता। रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता। वेदवेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः। सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान्। सर्वलोकप्रियः साधुः आदीनात्मा विचक्षणः। सर्वदाभिगतः सद्भिः समुद्रैव सिन्धुभिः। आर्यसर्वसमश्चैव सदैकप्रियदर्शनः। स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः। समुद्रैव गाम्भीर्ये धैर्येण हिमवानिव। विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः। कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः। धनदेन समस्त्यागे सत्ये धर्मैवापरः। तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं। ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं। प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया।